वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहम् अद्य वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पाठ्यांशं अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति एकः पक्षः, वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति अपरः पक्षः। पक्षद्वयस्य शङ्काबीजं भाष्ये प्रदर्शितम्। तत्र पक्षद्वये वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः दोषवारणपूर्वकं सिद्धान्तितः पूर्वम्। इदानीं वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षः विचार्यते। द्वितीयः अंशः, यदि वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तर्हि नुड्विधि लादेश विनामेषु रुकारग्रहणं कर्तव्यम् इति दोषः प्रदर्शितः। नुड्विधिः, तस्मान्नुड्विहलः इति सूत्रे रुकारग्रहणं कर्तव्यम् इति प्रथमः दोषः, स च विचारितः। तत्र द्विहल् ग्रहणं न कर्तव्यमिति समाधानमपि उक्तम्। द्वितीयः दोषः, लादेशे रुकारग्रहणं कर्तव्यम् इति, कृपोरोलः, तत्रापि दोषः। कृप उः रः लः इति योगविभागेन स च दोषः विचारितः, परिहृतः। अयं विचारः अग्रे करिष्यते। तृतीयः दोषः, विनामे, विनामः नाम णत्वम्, विनामे रसाभ्यां नौनः समानपदे इति सूत्रे रुकारग्रहणं कर्तव्यम् इति विचारः प्रवृत्तः, स च दोषोऽपि वारितः। अन्यः मुख्यः अंशः, यदि वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तर्हि प्लुतावै च इदुतौ इति चतुर्मात्रिकत्वसम्पादनाय इदं सूत्रं कर्तव्यमिति ग्रहणवादिना गौरवम् उद्भावितं, स च दोषोऽपि वारितः। तदनन्तरं ग्रहणवादिना अन्यः दोषः उत्थापितः, तुल्यरूपे संयोगे द्विव्यञ्जनाश्रयविधिः वक्तव्यः इति। यत्र तुल्यावयवकः संयोगः भवति तत्र संयोगसंज्ञा न प्राप्नोति एकवर्णत्वात्। अतः यदि संयोगसंज्ञा न स्यात् तर्हि संयोगे परे गुरुसंज्ञा न स्यात् तर्हि प्लुतोऽपि न स्यात् इति दोषः उद्भावितः, अग्रहणवादिना स च दोषोऽपि परिहृतः। अन्ते वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षः स्थापितः। उपोद्घातः, भाष्ये किमुक्तं, कुतः पुनरियं विचारणा इति। नाम वर्णैकदेशाः गृह्यन्ते न गृह्यन्ते इति विचारणा नाम संशयः। अयं संशयः कुतः आगतः, संशयस्य बीजं किम् इत्युक्तौ भाष्ये एव उक्तं, समुदायः उपदिष्टः वर्णसमाम्नाये, अवयवा अपि उपदिष्टाः, अतः वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षस्य इति शङ्कायाः बीजम् इदं भवति। तदनन्तरं किमुक्तं, समुदाये अवयवाः अभ्यन्तराः इति। समुदाये अवयवश्च अभ्यन्तरः, अभ्यन्तरः नाम तिरोहितः,
समुदाये अवयवानां तिरोहितत्वात् वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षः आगतः। एवं रीत्या पक्षद्वयं तत्र आगतम्। तत्र वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षः विचारितः पूर्वम्। इदानीं न गृह्यन्ते इति अग्रहणपक्षः विचार्यते। तस्मिन् पक्षे दोषत्रयम् उद्भावितम्। प्रथमः तत्र नुड्विधौ, कुत्र तस्मान्नुड्विहलः, ऋधुधातुः, तस्य द्विहल्त्वं नास्ति। यदि द्विहल्त्वं नास्ति तस्मान्नुड्विहलः इति सूत्रेण नुडागमो न स्यात्। आनृधतुः इति रूपं न सिद्ध्येत् इति दोषः उद्भावितः। द्विहल् ग्रहणं न करिष्यते इत्यादि रीत्या स च दोषः परिहृतः। तदनन्तरं लादेशः, कृपो रोलः, तत्र ऋकारग्रहणं कर्तव्यम् इत्युक्तम्। सोऽपि दोषः योगविभागेन परिहृतः। अन्यः दोषः विनामे ऋकारग्रहणं कर्तव्यम् इति। विनामः नाम रसाभ्यां नोनः समानपदे इति सूत्रम्। तत्र मातॄणां यदि वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तर्हि णत्वनिमित्तं रेफः नास्ति। यदि रेफः नास्ति तर्हि कथं तत्र णत्वस्य प्रवृत्तिः? तादृशस्थले णत्वसम्पादनाय विनामे ऋकारग्रहणं कर्तव्यम् इति दोषः उद्भावितः। ज्ञापकेन स च दोषोऽपि वारितः अग्रहणवादिना। पुनः ग्रहणवादी किं वदति? तत्र वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते चेत् ऐतिकायनः, ऐकारस्य प्लुतः कार्यः। ग्रहणपक्षे दोषः नास्ति। कुतः? अकारस्य एका मात्रा, इकारस्य प्लुतः मात्रात्रयम् आहत्य चतस्रः मात्राः, अतः चतुर्मात्रिकः भवति। परन्तु वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षे यदि ऐकारस्य प्लुतः समुदायस्य प्लुतः स्यात् तर्हि त्रिमात्रिकः स्यात्, चतुर्मात्रिकत्वं न सिद्ध्येत्। तदर्थं किं वक्तव्यम्? प्लुता वै च इदुतौ, प्लुतौ ऐचः, इदुतौ प्लुतौ इति। इदुतोः प्लुतः कर्तव्यः, इदुतोरेव इति नियमार्थम् इदं सूत्रम् आवश्यकम् इति गौरवम् उद्भावितम्। केन? ग्रहणवादिना। तर्हि अग्रहणवादी तं दोषं परिहरति। सूत्रमस्ति, अपूर्वतया आवश्यकता नास्ति इति तं दोषम् अग्रहणवादी परिहृतवान्। तदनन्तरं ग्रहणवादी दोषान्तरं प्रदर्शितवान्। कः दोषः इत्युक्तौ तुल्यरूपावयवके संयोगे, तुल्यरूपावयवके संयोगे द्विव्यञ्जनाश्रयविधिः। नाम द्विव्यञ्जनाश्रयविधिः नाम संयोगः। यत्र तुल्यरूपयोः अवयवयोः संयोगः वर्तते तत्र संयोगसंज्ञा न प्राप्नोति। कुत्र? कुक्कुटः, पिप्पली, पित्तम्। अत्र सवर्णग्राहकत्वं नास्ति, एकवर्णत्वम्। यदि एकवर्णत्वं तर्हि तुल्यरूपत्वेन तत्र द्विव्यञ्जनाश्रयः नाम संयोगसंज्ञा न प्राप्नोति। यदि संयोगसंज्ञा न स्यात् तर्हि पूर्वतनस्य गुरुसंज्ञा न स्यात् तर्हि गुरोरनृतः इति प्लुतः न स्यात् इति दोषः उद्भावितः। स च दोषोऽपि अग्रहणवादिना
प्रकारांतरेण वारितः कुतः पुनरियं विचारणा इति किल भाष्यम् वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते न वा कुतः पुनरियं विचारणा कश्चात्र विशेषः इति तत्र किमुक्तं वर्णसमाम्नाये अवयवाः नाम स्वतंत्राः वर्णाः उपदिष्टाः आकारे अवयवद्वयं वर्तते नाम स्वतंत्र वर्ण सदृश आकार द्वयम् एवं ऋकारे रेफ सदृशः अवयवः रेफः वर्तते लुकारे लकार सदृशः अवयवः लकारः वर्तते संध्यक्षराणि सन्ति एवोंग अयौच तत्रापि स्वतंत्र वर्ण सदृश अवयवाः अकारः वर्तते इकारोकारो वर्तेते तत्र प्रश्नः भवति गृह्यन्ते वा न वा वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते वा न वा इति शङ्कायाः बीजं भाष्ये प्रदर्शितं समुदायः उपदिष्टः अवयवा अपि अत एव गृह्यन्ते वा इति शंका जायते समुदायश्च समुदाये च अवयवः अभ्यंतरः अभ्यंतरः तिरोहितः भवति समुदाये अवयवः अत एव अग्रहणपक्षः एवं पक्षद्वयमागतम् आदौ कः पक्षः विचारितः ग्रहणपक्षः विचारितः ग्रहणपक्षे बहवः दोषाः दर्शिताः स्मर्यन्ते इति मन्ये तत्र आद्यः दोषः संध्यक्षरे समानाक्षर समानाक्षराश्रय विधिप्रतिषेधः इति संध्यक्षरे समानाक्षराश्रय विधेः प्रतिषेधो वक्तव्यः इति तदनन्तर दोषः दीर्घे ह्रस्वविधिप्रतिषेधः इति एवं रीत्या बहवः दोषाः उत्थापिताः द्वितीयादयः दोषाः वारिताः परन्तु प्रथमः दोषः न वारितः अन्ते किमुक्तं सर्वेषामेष परिहारः इति कथं परिहारः कृतः नाव्यपवृत्तस्य अवयवे तद्विधिः यथा द्रव्येषु एतत् सर्वं पूर्वं सर्वं तत्र पाठितं नाव्यपवृत्तस्य अवयवे तद्विधिः अभिन्नबुद्धिविषयस्य अवयवे तद्विधिः स्वतन्त्रवर्णाश्रयविधिः न प्राप्नोति व्यपवृत्तम् अव्यपवृत्तम् व्यपवृत्तं नाम भेदः एतत् सर्वं पूर्वं पाठितं पुनः आवश्यकता नास्ति इदानीं द्वितीयः पक्षः आरभ्यते वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति यदि वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते तर्हि नुड्विधि लादेश विनामेषु ऋकारग्रहणं कर्तव्यम् इति दोषप्रदर्शकं प्रथमं वार्तिकम् प्रथमः दोषः कः अस्ति नुड्विधौ ऋकारग्रहणं कर्तव्यम् इति नुड्विधिः कुत्र तस्मान्नुड्विहलः तस्मात् नुट् द्विहलः कृतदीर्घात् द्विहलः धातोः नुडागमः विधीयते किमुदाहरणम् अर्चधातुः लिट् अर्च अर्च अभ्यासकार्याणि अ अर्च अत आदेः अभ्यासस्य आदेः अतः दीर्घः आ अर्च इदानीम् अर्च द्विहल् धातुः अतः तस्मान्नुड्विहलः नुडागमः भवति आनर्च इति रूपं सिध्यति परन्तु रुध्धातुं स्वीकुर्मः आनृधतुः
रुधधातोः लिटि प्रथमपुरुष द्विवचनम् द्वित्वं क्रियते लिडिधातोर्णभ्यासस्य रुध रुध हलादिशेषः रुध अथवा उरत् अभ्यासरुवर्णस्य अत्वं रपरत्वं हलादिशेषः आ रुध अत आदेः आ रुध इदानीं तस्मान्नुड्विहलः इति नुडागमः कर्तव्यः नुडागमः द्विहलः धातोः भवति ग्रहणपक्षे दोषः नास्ति वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इत्युक्तौ रुकारस्थः रेफः गृह्यते रेफग्रहणेन गृह्यते तर्हि रुध् धातुः द्विहल् भवति तत्पक्षे दोषः नास्ति यदि न गृह्यन्ते तर्हि रुध् धातुः एकाच् द्विहल् न भवति द्विहल् न भवति तर्हि नुडागमः न प्राप्नोति अतः तत्र नुडागम सम्पादनाय किं वक्तव्यम् रुकारे च इति वक्तव्यम् रुकारग्रहणं कर्तव्यम् तस्मान्नुड्विहलः इति सूत्रे किं वक्तव्यम् रुकारग्रहणं तत्र कर्तव्यम् अयं दोषः अग्रहणपक्षे दोषः वर्तते रुकारग्रहणं कस्मिन् पक्षे कर्तव्यम् अग्रहणपक्षे कर्तव्यम् ग्रहणपक्षे आवश्यकता नास्ति पुनः अग्रहणवादी यः दोषः ग्रहणवादिना दत्तः कः दोषः दत्तः नुड्विधौ रुकारग्रहणं कर्तव्यम् इति स च दोषः अग्रहणवादिना परिह्रियते कथं परिह्रियते तस्मान्नुड्विहलः इति सूत्रे द्विहल् ग्रहणं न करिष्यते इति तत्र द्विहल् ग्रहणं मास्तु तस्मान्नुट् तावन्मात्रं भवतु नाम कृतदीर्घात् परस्य धातोः नुडागमः भवति तर्हि आनृधतुः द्विहल्त्वं नापेक्ष्यते दोषः वारितः इत्युक्तौ ग्रहणवादी इदानीं दोषं प्रदर्शयति यदि द्विहल् ग्रहणं न करिष्यते तर्हि अटधातुं स्वीकुर्मः आ लिट् आट आटतुः आटुः आटतुः अटधातोः लिट् प्रथमपुरुष द्विवचनम् अत अभ्यासकार्याणि अत आदेः आ अट् इति भवति आ अट् इदानीं द्विहल् ग्रहणं नास्ति यदि द्विहल् ग्रहणं नास्ति तर्हि किं भवति तस्मान्नुट् अनेन सूत्रेण अत्रापि नुडागमः प्रसज्येत आटतुः इति न आनटतुः इति किमपि अनिष्टं रूपं स्यात् एवं रीत्या द्विहल् ग्रहणाभावे दोषः शङ्कितः अतः द्विहल् ग्रहणम् अवश्यं कर्तव्यम् यदि द्विहल् ग्रहणं करिष्यते तर्हि आनृधतुः इत्यत्र इत्यादौ नुडागमः न प्राप्नोति तद्वारणाय रुकारग्रहणं नुड्विधौ कर्तव्यं किल इति अग्रहणवादिनः उपरि ग्रहणवादी शङ्काम् उद्भावयति अग्रहणवादी दोषं वारयति मास्तु द्विहल् ग्रहणं तर्हि आटतुः इत्यत्र नुडागमः प्राप्नोति किल इत्युक्तौ न अश्नोतेश्च इति एकं सूत्रमस्ति दीर्घात् अभ्यासात् अवर्णात् परस्य नुडागमः स्यात् अश्नोतेश्च इति सूत्रस्य गोवार्थः दीर्घात् अभ्यासादवर्णात् परस्य अश्नोतेः नुडागमः भवति इति अशोव्याप्तौ तस्य लिटि कथं भवति
आनशे कथम इदानीम अश तप्रत्ययः लिटस्तजयोरे शिरेच अश ये द्वित्वं अभ्यास कार्याणि आ अश ये अत आदेः आ अश ये इदानीं नुडागमः कर्तव्यः अयम् अश धातुः द्विहल् न भवति यदि द्विहल् न भवति तर्हि नुडागमः न प्राप्नोति नुडागम संपादनाय किमुक्तम् अश्नोतेश्च इति सूत्रमुक्तम् परन्तु इदानीं द्विहल् ग्रहणं नास्ति अश्नोते तस्मान्नुद्विहलः इति सूत्रे द्विहल् ग्रहणं नास्ति यदि द्विहल् ग्रहणं नास्ति तर्हि तस्मान्नुट् इति सूत्रेणैव नुडागमः सिध्यति तर्हि अश्नोतेश्च इति सूत्रं व्यर्थं सत् नियमाय कल्पते कथं नियमः अवर्णोपधस्य यदि नुडागमः स्यात् तर्हि अश्नोतेरेव अश् अवर्णोपधः अट् अवर्णोपधः अत्र नियमः कथं वर्तते अवर्णोपधस्य यदि नुडागमः स्यात् केवलं अश् धातोरेव एवञ्च अन्ये अवर्णोपधाः ये धातवः वर्तन्ते ते धातवः व्यावर्त्यन्ते नाम तेषां धातूनां नुडागमः न भवति इति एवं रीत्या अश्नोतेश्च इति नियमेन कः दोषः वारितः अग्रहणपक्षे दोषः वारितः कुत्र आटतुः इत्यत्र आटतुः इत्यत्र नुडापत्तिः दोषः वारितः एवञ्च नुड्विधौ रुकारग्रहणं न कर्तव्यम् इति सिद्धम् इदानीं द्वितीयः दोषः लादेशे रुकारग्रहणं कर्तव्यम् इति लादेशे कुत्र कृपो रोलः कृपः कृपेः कृपधातोः रेफस्य लकारः विधीयते इदानीं कृप् ऋकारस्य लुकारः अपेक्षते क्लुप् इति परन्तु अत्र वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति पक्षे ऋकारस्थस्य रेफसदृशस्य लकारसदृशः न भवति ग्रहणपक्षे दोषः नास्ति अतः कृपोरोलः इति सूत्रे ऋकारग्रहणं कर्तव्यम् इति दोषः उद्भावितः केन ग्रहणवादिना एवं चेत् कृपः ऋकारस्य लुकारः भवति इति परन्तु अग्रहणवादी दोषं परिहरति कृपोरोलः इत्यत्र योगद्वयमस्ति कृपः रः लः इति एकः योगः द्वितीयः कृप उः रः लः कृप इति लुप्तषष्ठ्यन्तं पदम् कृपेः रेफघटितः यः ऋकारः तस्य लकारघटितः आदेशः भवति अथवा कृपेः यः ऋकारः तस्थः यः रेफसदृशः तस्य लकारसदृशः भवति एवञ्च कृपोरोलः कृपा उः रः लः इति यः कृपोरोलः इत्यस्य द्वितीयः योगः वर्तते तेन योगेनैव लत्वं सिध्यति तदर्थं ऋकारग्रहणस्य आवश्यकता नास्ति इति अग्रहणवादिना दोषः परिहृतः कथं परिहृतः द्वितीययोगेन परिहृतः पुनः वदति प्रथमयोगोऽपि भवतु कृपः रः लः इति योगोऽपि भवतु तस्मिन् योगेऽपि
दोषः परिहर्तुं शक्यते। कथम् इत्युक्तौ स्फोटवादी तेन तत्र किमुक्तम् अथवा उभयतः स्फोटमात्रं निर्दिश्यते रश्रुतेः लश्रुतिर्भवति इति। अथवा अथवा नाम पक्षांतरेण परिहारः उच्यते। कृपः रः लः इति पक्षेपि परिहारः उच्यते। कथम् उभयतः स्फोटमात्रं निर्दिश्यते इति पूर्वम् उपपादितम्। वैयाकरणानां मते स्फोटः वाचकः भवति, वाच्योऽपि स्फोट एव भवति। नित्यशब्दवादिनः वैयाकरणाः स्फोटस्य व्यञ्जकः प्राकृतध्वनिः भवति। श्रोत्रेन्द्रियग्राह्यः यः ध्वन्यात्मकः शब्दः भवति तेन हृदयस्थः यः शब्दः वर्तते मध्यमानादः सः व्यज्यते तस्यैव स्फोट इति नाम। प्रक्रिया कार्याणि सर्वाण्यपि तत्रैव प्रवर्तन्ते इति वैयाकरणानां सिद्धान्तः। इदानीं किमुच्यते? उभयतः स्फोटमात्रं निर्दिश्यते। उभयतः, उभयतः नाम रः लः। रः इत्यत्रापि स्फोटः, लः इत्यत्रापि स्फोटः निर्दिष्टः। तस्य को वार्थः? रश्रुतेः लश्रुतिर्भवति। रश्रुतेः रः श्रुतिः व्यञ्जकः ध्वनिः यस्य सः रश्रुतिः नाम व्यञ्जकः ध्वनिः कस्य भवति? अन्यपदार्थः कः? व्यङ्ग्यः यः भवति सः स्फोटात्मकः शब्दः। एवञ्च रश्रुतेः रेफावभासिनः यः स्फोटः वर्तते तस्य लकारावभासि लकारः लस्फोटः भवति। रेफावभासिनः रस्फोटस्य लकारावभासि लस्फोटः भवति रश्रुतेः लश्रुतिर्भवति इति। एवं रीत्या कृपः रः लः इति योगेऽपि दोषः परिहृतः। एतावता नुड्विधौ ऋकारग्रहणम् न कर्तव्यम् इत्युक्तम्, लादेशे ऋकारग्रहणम् न कर्तव्यम् इत्युक्तम्। इदानीं तृतीयः दोषः अवशिष्टः किमिति? नुड्विधिलादेश विनामेषु इति किल। विनामः, विनामः नाम अणत्वम्। कुत्र? रसाभ्यां नवनः समानपदे अणत्वनिमित्तं रेफः अथवा शकारः। मातॄणां मातृ आम्, नुडागमः दीर्घः नामी दीर्घः मातॄणाम्। इदानीम् अणत्वं कर्तव्यम्। कथम्? रसाभ्यां नवनः समानपदे अग्रहणपक्षे नत्वस्य प्राप्तिः नास्ति। कुतः नास्ति इत्युक्तौ, वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते। यदि न गृह्यन्ते तर्हि रेफ सदृशः रेफः तत्र नास्ति, नाम णत्वनिमित्तं नास्ति। यदि णत्वनिमित्तं नास्ति तर्हि रसाभ्यां नवनसमानपदे इति सूत्रं न प्रवर्तेत। ग्रहणपक्षे अयं दोषः नास्ति। कुतः? वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते, अर्थात् ऋकारस्थः रेफः स्वतन्त्रः यः रेफः वर्तते तेन साकम् अयमपि अवयवः गृह्यते। एवञ्च तस्मिन् पक्षे अणत्व अनापत्तिः नास्ति। कस्मिन् पक्षे दोषः? अग्रहणपक्षे दोषः। एवञ्च अग्रहणपक्षे ऋकारग्रहणं विनामे कर्तव्यम् इति ग्रहणवादिना अग्रहणवादिपक्षे दोषः उद्भावितः। ग्रहणवादिना कथं दोषः उद्भावितः?
ऋकारस्थः अग्रहणपक्षे अणत्वं न प्राप्नोति इति भवतु। ग्रहणपक्षे ऋकारस्थः रेफः वर्तते, अणत्वनिमित्तं वर्तते, अतः मत्पक्षे रसाभ्यां नौनः समानपदे प्रवर्तते इति। परन्तु अग्रहणवादी आक्षिपते परितः अज्भक्तिः इति किल, अज्भक्तिः रेफानन्तरम् अज्भक्तिः वर्तते अवयवः, भक्तिः नाम अवयवः, अज्भक्तिः वर्तते तेन व्यवधानात् तत्र कथं नत्वं प्रवर्तते, रेफात् नकारः परत्वेन नास्ति तर्हि कथं प्रवर्तते इति आक्षेपः कृतः केन, अग्रहणवादिना। तदानीं ग्रहणवादी परिहरति आक्षेपं, रसाभ्यां नौनः समानपदे मास्तु तत्सूत्रं, तत्सूत्रस्य प्रवृत्तिर्मास्तु, परन्तु अट्कुप्वाङ्नुं यवायेपि, अट्कुप्वाङ्नुं यवायेपि, अट्कवर्ग पवर्ग आङ्नुं एतैः व्यस्तैः यथासम्भवं मिलितैश्च रसाभ्यां परस्य नस्य अणत्वं प्रवर्तते। एवञ्च अज्भक्तिः इति भवता उच्यते, एवञ्च अच अटा व्यवधानेऽपि अणत्वं भवत्येव मत्पक्षे नाम ग्रहणवादिपक्षे ऋकारग्रहणस्य आवश्यकता नास्ति, भवत्पक्षे नाम अग्रहणवादिपक्षे ऋकारग्रहणं कर्तव्यमेव किल, अतः दोषः भवतः पक्षे इति ग्रहणवादिनः विचारः। अग्रहणवादी वदति भवता किमुक्तम् अट्कुप्वाङ्नुं यवायेऽपि इति सूत्रेण णत्वं भवति, रेफात् परस्य नकारस्य अटा व्यवधानेऽपि णत्वं प्रवर्तते इति। परन्तु योऽयं व्यपवृत्तः भवति सः स्वतन्त्रतया ग्रहीतुं शक्यते, परन्तु अत्र कः वर्तते, अव्यपवृत्तं भवति एतत्। योऽयं सन्ध्यक्षर्भवन्मतरीत्या, भवन्मते किमस्ति, सन्ध्यक्षरगतानि यानि इकारादीनि अक्षराणि सन्ति तानि स्वतन्त्रवर्णैः गृह्यन्ते इति किल, भवता उक्तं, भवतु अङ्गीकरोमि। तत्र सन्ध्यक्षरे यः एकारे यः अकारः वर्तते अथवा एकारे यः इकारः वर्तते सः स्वतन्त्रवर्णेन साकम् ऐ उन् स्वतन्त्रवर्णाः तत्र सन्ति तैः साकं गृह्यन्ते नाम तत्प्रयुक्तकार्याणि प्रवर्तन्ते प्रवर्तन्तां नाम। कुतः तत्र व्यपवृत्तत्वं वर्तते नाम भेदबुद्धिः वर्तते, परन्तु अत्र योऽयम् अज्भक्तिः वर्तते ऋकारे स च व्यपवृत्ततया नैव दृश्यते, अजवयवः यः वर्तते सः भिन्नतया कुत्रापि न दृश्यते, व्यपवृत्तत्वं नास्ति। यदि व्यपवृत्तत्वं नास्ति तर्हि अकारादिग्रहणेन ग्रहणं न वर्तते, तर्हि अट्प्रत्याहारान्तर्गतः न भवति। यदि अट्प्रत्याहारान्तर्गतः न भवति अटाव्यवधानेऽपि णत्वं भवति इति प्रवर्तयितुं न शक्यते। अतः ग्रहणवादिमतेऽपि अट्मातॄणामित्यत्र णत्वं न प्रसज्यते, तन्मतेऽपि ऋकारग्रहणं कर्तव्यमेव किल इति अग्रहणवादिनः आक्षेपः। ग्रहणवादी प्रकारान्तरेण दोषं वारयति। रसाभ्यां नौनः समानपदे इति एकं सूत्रम्, अट्कुप्वाङ्नुं व्यवायेऽपि इति अपरं सूत्रम्। अत्र योगविभागः क्रियते, रसाभ्यां नौनः इति एकः योगः, व्यवाये अपरः योगः, अट्कुप्वाङ्नुम्भिः इति तृतीयः योगः।
प्रथमस्य योगस्य कोवार्थः रसाभ्याम रेफशकाराभ्याम परस्य नकारस्य णत्वं भवति इति प्रथमयोगस्य अर्थः। द्वितीययोगस्य कोवार्थः व्यवायेपि व्यवायेपि णत्वं भवति इति द्वितीययोगस्य अर्थः। तृतीययोगः कः वर्तते अट्कुप्वाङ् नुम्भिः अट्कुप्वाङ् नुम्भिः व्यवायेपि रेफशकाराभ्यां परस्य नकारस्य अणत्वं प्रवर्तते इति। द्वितीययोगेनैव णत्वं सिध्यति। तृतीययोगः किमर्थः व्यवाये इति योगेनैव णत्वं सिध्यति, अतः तृतीययोगस्य आवश्यकता नास्ति। तृतीययोगः व्यर्थः सन् ज्ञापयति। किं ज्ञापयति व्यर्थः सन् किं ज्ञापयति इत्युक्तौ अक्षरसमाम्नायिकैः व्यवाये एतैरेव व्यवाये णत्वं प्रवर्तते इति। अक्षरसमाम्नायिकैः व्यवाये एतैरेव व्यवाये णत्वं प्रवर्तते इति। इदानीं कुत्र मातॄणाम् अज्भक्तिः, अन्यत्र सर्वत्रापि दोषः नास्ति, परन्तु मातॄणाम् नियमः कथं वर्तते अक्षरसमाम्नायिकैः व्यवाये। इदानीं ऋकारान्तर्गतः अज्भक्तिः अक्षरसमाम्नायिको वा नास्ति? वर्णसमाम्नाये ऋकारान्तर्गतः अज्भक्तिः नास्ति किल? अतः यदि नास्ति तर्हि नियमेन प्रवर्तते, नियमकोट्यप्रविष्टत्वं नियमकोटौ न प्रविशति। यदि नियमकोटौ न प्रविशति तर्हि व्यावृत्तिः न भवति। यदि व्यावृत्तिः न भवति तर्हि अट्कुपाण्णुं यवायेपि इति सूत्रेण णत्वं भवत्येव इति। एवं रीत्या ग्रहणवादी णत्वं साधयामास। अग्रहणवादिना किमुक्तम्? अग्रहणपक्षे मातॄणाम् इत्यत्र तत्र ऋकारग्रहणं कर्तव्यं वा न वा इति विचारः प्रवर्तते किल। इदानीम् अग्रहणपक्षे मातॄणाम् इत्यत्र णत्वम् अग्रहणवादी ज्ञापकेन साधयितुं प्रयतते। मध्ये कश्चन तटस्थः आगतः, सः वदति क्षुभ्नादिषु च इति सूत्रमस्ति, तेन सूत्रेण किं विधीयते? णत्वं निषिध्यते, णत्वनिषेधकं सूत्रं तत्। तत्र क्षुभ्नादिषु नृणमनशब्दः पठितः किमर्थम्? णत्वनिषेधाय इति। णत्वनिषेधाय नृणमनशब्दः पठितः। इदानीं वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते किल? यदि न गृह्यन्ते तर्हि रसाभ्यान्नोनस्तमानपदे इति णत्वस्य प्राप्तिरेव नास्ति। यदि णत्वस्य प्राप्तिः नास्ति तर्हि क्षुभ्नादिषु तत् पाठः व्यर्थः सन् ज्ञापयति। किं ज्ञापयति? ऋकारात् परस्य नकारस्य णत्वं न भवति, ऋकारान्नस्य णत्वं न भवति इति ज्ञापयति। ग्रहणवादी तटस्थेन किमुक्तम्? नृणमनशब्दः ज्ञापकः इति। ग्रहणवादी तटस्थेन यत् ज्ञापकमुक्तं तत् ज्ञापकं निरस्यति। कथम्? नृणमनशब्दस्य यदि चारितार्थ्यं वर्तते तर्हि ज्ञापनाय न कल्पते। कुत्र? नृणमनस्य अपत्यम् नार्नमनिः नृणमनस्य अपत्यम्। अपत्यार्थे इञ् प्रत्यये कृते आदिवृद्धौ नृ नार्नमनि यस्य चकारलोपः नार्नमनि
इदानीमत्र रसाभ्यां नोनः समानपदे इति सूत्रेण णत्वं प्राप्नोति। तस्य णत्वस्य वारणाय शुभ्नादिषु नृनमन शब्द पाठः आवश्यकः इति। एवं रीत्या ग्रहणवादिना तटस्थेन यत् ज्ञापकत्वं प्रदर्शितं तत् ज्ञापकत्वं निराकृतं केन ग्रहणवादिना। एवं स्थिते सिद्धान्ते अग्रहणवादी ज्ञापकांतरेण मातृणामित्यत्र अणत्वं साधयति। कथं क्षुभ्नादिषु च इत्यत्र किं पठ्यते इत्युक्तौ तृप्नोति शब्दः पठ्यते। क्षुभ्नादिषु तृप्नोति शब्दः पठ्यते। तृप्नोति वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते। तर्हि रसाभ्यां नोनः समानपदे इति सूत्रेण णत्वस्य प्राप्तिरेव नास्ति। तर्हि तद्व्यर्थं सत् तद्व्यर्थं सत् नाम शुभ्नादिषु तृप्नोति शब्दपाठः व्यर्थः सन् ज्ञापयति। किं ज्ञापयति? रुवर्णान्नस्य णत्वं भवति। रुवर्णात् परस्य नकारस्य णत्वं भवति। पूर्वमपि तथैव तटस्थेन किमुक्तं नृणमन शब्दपाठस्य वैयर्ध्यं कल्पयित्वा रुवर्णात् नस्य णत्वं भवति इति कल्पयामास। परन्तु नार्नमणिः इत्यत्र चारितार्ध्यं दृश्यते इति ग्रहणवादिना उक्तं। तर्हि सिद्धान्तिना किमुच्यते? तृप्नोति शब्दपाठः व्यर्थः सन् किं ज्ञापयति? रुवर्णात् नस्य णत्वं भवति इति ज्ञापयति। एवञ्च मातॄणाम् इत्यत्र दोषः नास्ति। विनापि विनामेपि ऋकारग्रहणस्य आवश्यकता नास्ति इति। एवं रीत्या दोषत्रयं परिहृतम् अग्रहणवादिना। तटस्थः पुनः ज्ञापकत्वं समर्थयति। कथम्? असिद्धं बहिरङ्गमन्तरङ्गे नार्नमणिः इत्यत्र किमुक्तं? चारितार्ध्यमुक्तं। तत्र णत्वम् आवश्यकं, णत्वं प्रवर्तते। तन्निषेधाय नृणमनशब्दपाठः चरितार्थः किल इति किल। इदानीं किमुच्यते? असिद्धं बहिरङ्गमन्तरङ्गे अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गम् असिद्धं भवति। प्रकृते अन्तरङ्गे अणत्वे कर्तव्ये कुत्र? नार्नमणिः। अन्तरङ्गे णत्वे कर्तव्ये बहिरङ्गस्य वृद्धेः असिद्धत्वम्। यदि वृद्धेः असिद्धत्वं तर्हि णत्वनिमित्तं णत्वनिमित्तभूतः रेफः नास्ति। यदि रेफः नास्ति तर्हि णत्वस्य प्रसक्तिः नास्ति। तर्हि नृणमनशब्दपाठस्य वैयर्ध्यं तद्व्यर्थं सत् किं ज्ञापयति? रुवर्णात् नस्य णत्वं भवति इति ज्ञापयति इति तटस्थेन पुनः ज्ञापकत्वं समर्थितम्। एवं रीत्या तटस्थस्य मते नृणमनशब्दपाठः तत्र ज्ञापनाय कल्पति। सिद्धान्तिमते क्षुभ्नादिषु यः तृप्नोति पाठः वर्तते सः ज्ञापनाय कल्पते इति। मध्ये कश्चन एकदेशी प्रविष्टः, सः किं वदति? प्रकारान्तरेण साधयति रुवर्णात् परस्य नस्य णत्वम्। किमिति? तत्र एकं सूत्रं वर्तते, छन्दस्युरुत् अवग्रहात्, छन्दसि ऋत् अवग्रहात् इति। तत्र ऋत् इति लुप्तपञ्चमीकं पदम्। ऋतः परस्य नस्य णः भवति इति पृथक् पदम्। ऋतः परस्य नस्य णः भवति। एवञ्च मातॄणाम् इत्यत्र णत्वं सिध्यति। एवं रीत्या
त्रयः दोषवारणे त्रयः पक्षाः आगताः, तटस्थस्य एकः पक्षः, एवं एकदेशिनः एकः पक्षः, सिद्धान्तिनः तृप्नोति शब्दपाठः ज्ञापनाय कल्पते इति अपरः पक्षः। यः कोऽपि पक्षो वा भवतु, अयं दोषः वारितः, विना मे रुकारग्रहणं कर्तव्यम् इति दोषः वारितः। ग्रहणवादी पुनः अग्रहणवादी मते दोषं प्रदर्शयति। वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते, भवतु, तर्हि ऐतिकायनः इत्यादिकम् एकम् उदाहरणं पश्यामः। तत्र प्लुतः कर्तव्यः, गुरोरनृतः इति प्लुतः कर्तव्यः। प्लुतः कस्य भवति? ऐकारस्य। यदि ऐकारस्य प्लुतः त्रिमात्रिकः भवति, चतुर्मात्रिकत्वं नागच्छेत्। ग्रहणवादिमते अयं दोषः नास्ति। कुतः? वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते, अतः ऐकारे इकारस्य प्लुतः अकारस्य एका मात्रा, इकारस्य तिस्रः मात्राः, आहत्य चतस्रः मात्राः, अतः ग्रहणपक्षे दोषः नास्ति। अग्रहणपक्षे एतद्दोषवारणाय किं वक्तव्यम्? प्लुता वै च इदुतौ इति सूत्रं वक्तव्यम्, गौरवं वर्तते इति ग्रहणवादिना आक्षेपः कृतः। तर्हि अग्रहणवादी दोषं वारयति। सूत्रमस्ति अष्टाध्याय्याम्, अपूर्वतया कर्तव्यं वा? नास्ति। यत् सूत्रं वर्तते तदेव सूत्रम् अस्माभिः उपयुज्यते। कुत्र गौरवं वर्तते? गौरवं नास्ति। अतः अग्रहणवादिमतेऽपि प्लुता वै च इदुतौ इति सूत्रम् अपूर्वतया कर्तव्यं वा न कर्तव्यम्? यदस्ति तदेव अत्र स्वीक्रियते। अतः लाघवगौरवचर्चा अग्रहणवादिमतेऽपि नास्ति इति अयमपि दोषः अग्रहणवादिना परिहृतः। ग्रहणवादी पुनः दोषान्तरं प्रदर्शयति। तुल्यरूपे संयोगे द्विव्यञ्जनाश्रयविधिः इति। तुल्यरूपे संयोगे, यत्र तुल्यरूपावयवकः संयोगः वर्तते, तत्र द्विव्यञ्जनाश्रयः, द्विव्यञ्जनाश्रयः विधिः नाम संयोगः, संयोगसंज्ञा न भवेत्। अयं दोषः कुत्र? ककारद्वयसंयोगः, पकारद्वयसंयोगः, तकारद्वयसंयोगः, कुक्कुटः, पिप्पली, पित्तम्, एतादृशस्थले एकवर्णत्वम् आगच्छेत्। यदि एकवर्णत्वं, तर्हि कुतः? वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते। यदि न गृह्यन्ते, तर्हि एकवर्णत्वात् अथवा अनुदित्तवर्णस्य जाप्रत्ययः इति सवर्णग्राहकत्वं वर्तते किल, यच्युक्तौ अन्त्वं नास्ति, अतः ग्राहकत्वमपि नास्ति, अतः एकवर्णत्वमेव। यदि एकवर्णत्वं, तर्हि संयोगसंज्ञा न भवेत्। यदि संयोगसंज्ञा न स्यात्, तर्हि संयोगे गुरु, पूर्वस्य गुरुसंज्ञा न भवेत्। यदि गुरुसंज्ञा न भवेत्, पिप्पली इत्यादौ गुरोरनृतोऽनञ्च स्याप्येकैकस्य प्राचाम् इति सूत्रेण प्लुतः न सिद्ध्येत्। पिप्पली इत्यादौ प्लुतः न सिद्ध्येत् इति दोषः दत्तः। तदानीम् अग्रहणवादी अमुं दोषं परिहरति। कथम् इत्युक्तौ, भवता किमुक्तम्? एकवर्णत्वात् इति। तुल्यरूपावयवके संयोगे द्विव्यञ्जनाश्रयविधिः इति। तुल्यरूपे संयोगे इति। अत्र ककारद्वयम्, ककारद्वयमित्युक्तौ एकमात्रिकः, एकवर्णः इति भवता उक्तम्, तर्हि एकमात्रिकः भवति। एकमात्रिकः हल् वर्णसमाम्नाये कुत्रापि उपदिष्टो वा? नोपदिष्टः। तर्हि
यदि नोपदिश्येत तर्हि असत् भवति असतः सत्वं कथम् अतः सत्वमेव तत्र वक्तुं न युज्यते यथा अकारादिना आकारादिग्रहणं तद्वत् अत्रापि अन्त्वं नास्ति एतेन अन्यस्य ग्रहणं इत्यपि वक्तुं न शक्यते अतः एकवर्णत्वेन इति आक्षेपः कर्तुं न शक्यते कुतः एकमात्रिकः हल् वर्णसमाम्नाये नास्ति नोपदिष्टः एतादृशः वर्णः नोपदिष्टः नोपदिष्टः इत्युक्तौ नास्ति ग्राहकत्वमपि नास्ति अनन्त्वात् अतः एकवर्णत्वं नोपयुज्यते एकवर्णत्वं नास्ति चेत् द्वौ अत एव भाष्ये किमुक्तं द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ इत्युक्तम् अतः संयोगसंज्ञा सिध्यत्येव दोषः नास्ति तुल्यरूपे संयोगे व्यञ्जनाश्रयविधिः वक्तव्यः इति दोषस्य अवसरः नास्ति ग्रहणवादी कुक्कुटः पिप्पली इत्यत्र एकवर्णत्वं नास्ति इति अग्रहणवादिना दोषः यथा कथञ्चित् तत्र अग्रहणवादिना परिहृतः तदानीं दोषान्तरं प्रदर्शयति ग्रहणवादी संयन्त संवत्सरः यल्लोकं संयन्त तत्र अनुनासिकः यकारः अनुनासिकः वकारः अनुनासिकः लकारः नाम अनुनासिक अननुनासिक भेदेन यबलाः द्विधा इति तत्र अन्त्वमस्ति सवर्ण ग्राहकत्वमस्ति अतः एकवर्णत्वं सारूप्यमस्ति किल यकारस्य यकारस्य सवर्णग्राहकत्वेन सावर्ण्येन सारूप्यमस्ति अर्थात् एकवर्णत्वमस्ति यदि एकवर्णत्वमस्ति तर्हि संयोगसंज्ञा न भवेत् यदि संयोगसंज्ञा न स्यात् गुरुसंज्ञा न भवेत् तर्हि प्लुतः न स्यात् किल कुत्र संयन्त संवत्सरः यल्लोकम् इत्यादौ तर्हि अग्रहणवादी दोषं परिहरति पूर्ववदेव अत्रापि परिहारः इति पूर्ववदेव पूर्ववदेव इत्युक्तौ न हि मात्रिकं व्यञ्जनमस्ति मात्रिका मात्रिकं व्यञ्जनं कुत्र अस्ति वर्णसमाम्नाये नास्ति यदि मात्रिकं व्यञ्जनं नास्ति तर्हि अनुपदिष्टस्य असत्त्वं वर्णसमाम्नाये मात्रिकस्य व्यञ्जनस्य अनुपदिष्टत्वेन तस्य सत्त्वा सत्ता सम्भावयितुं न शक्यते अतः एकवर्णत्वं नास्ति संयन्त इत्यादावपि वर्णद्वयमेव अतः अयं दोषोऽपि अयं दोषः नाम तुल्यसंयोगे तुल्यरूपसंयोगे द्विव्यञ्जनाश्रयविधिः वक्तव्यः इति दोषोऽपि नास्ति इति अयमपि दोषः परिहृतः एवं रीत्या सर्वान् दोषान् परिहृत्य अग्रहणवादी वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति सिद्धान्तितवान् परन्तु अत्र एकः प्रश्नः उदेति पूर्वं ग्रहणपक्षः सिद्धान्तितः अत्र अग्रहणपक्षः सिद्धान्तीक्रियते अनयोः पक्षयोः कः ग्राह्यः इति प्रश्नः भवति वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति तावत् भ्रान्तिमूलकम् सिद्धान्तपक्षस्तावत् वर्णैकदेशाः वर्णग्रहणेन न गृह्यन्ते इति अयं सिद्धान्तपक्षः